गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः। दशकं 80 स्यमन्तकम्। सत्राजितस्त्वमध लुब्धवदर्कलब्धं दिव्यं स्यमन्दकमणिं भगवन्नयाची तत्कारणं बहुविधं मम भाति नूनं तस्यात्मजां त्वयि रतां छलदो विवोढुम् अदत्तं तं तुभ्यं मणिवरमनेनाल्पमनसा प्रसेनस्तत्भ्राता गलभुवि वहन् प्रापमृगयाम् अहन्येनं सिंहो मणिमहसि मांसभ्रमवशात् कपीन्द्रस्तं हत्वा मणिमपि च बालाय ददिवान् शशंसु सत्राजिद्गिरमनु जनास्त्वां मणिहरं जनानां पीयूषं भवति गुणिनां दोषकणिका तद सर्वज्ञोऽपि स्वजनसहितो मार्गणपर प्रसेनं तं दृष्ट्वा हरिमपि गतो भूकपिकुहाम् भवन्तमवितर्कयन्नतिवया स्वयं जाम्बवान् मुकुन्दशरणं हि मां क इह रोद्धुमित्यालपन् विभो रघुपते हरे जय जयेत्यलं मुष्टिभिश्चिरं तव समर्चनं व्यथितभक्तचूडामणि बुद्ध्वाथ तेन दत्तां नवरमणीं वरमणिं च परिगृह्णन् अनुगृह्णन्नमुमागा सपदि च सत्राजिते मणिं प्रादा तदनु स खलु व्रीलालोलो विलोलविलोचनां दुहितरमहो धीमान् भामां गिरैव परार्पिताम् अदितमणिना तुभ्यं लभ्यं समेत्य भवानपि प्रमुदितमनास्तस्यैवादान्मणिं गहनाशया व्रीलाकुलां रमयति त्वयि सत्यभामां कौन्तेयदाहकथयाथ कुरून् प्रयाते हि गान्धिनेयकृतवर्मगिरा निपात्य सत्राजितं शतधनुर्मणिमाजहार शोकात् कुरूनुपगदामवलोक्य कान्तां हत्वा द्रुतं शतधनुं समहर्षयस्तां रत्ने सशङ्ग इव मैथिलगेहमेत्य रामो गदां समशिशिक्षत धार्तराष्ट्रम् अक्रूर एष भगवन् भवदिच्छयैव सत्राजित कुचरितस्य युयोज हिंसाम् अक्रूरतो मणिमनाहृतवान् पुनस्त्वं तस्यैव भूतिमुपधातुमिति ब्रुवन्ति भक्तस्त्वयि स्थिरतरः स हि गान्धिनेयस्तस्यैव कापथमदि कथमीश जाता विज्ञानवान् प्रशमवानहमित्युदीर्णं गर्वं ध्रुवं शमयितुं भवदा कृदैव यातं भयेन
कृतवर्मयुतं पुनस्तमाहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सुव्रतधरे विनिधाय तुष्यन् भामाकुजान्दशयन पवनेशपाया।